ॐ श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्तेच्चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे तत्र वयं तिलस्नेहने, चलभृतौ, पालरक्षणे, लूषहिंसायां, शुल्बमाने, शूर्पच, चुटछेदने, मुटसञ्चूरणे, पडिपसिनाशने, ततः व्रजसंस्कारगत्योः इति एतान् धातून् पठितवन्तः। ततः गतपाठे पङ्क्तयः इत्थमासन्। व्रजमार्गेति, व्राजयति, मार्गयति, यद्वा मार्गेति न धात्वन्तरं, व्रजधातुः मार्गसंस्कारे गतौ चेत्यर्थः इति द्विविधं व्याख्यानं तत्र मूलस्य दृष्टम्। अयं 12 पाठः चुरादिप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् तत्र 13 पाठः प्रकरणस्यास्य अस्माकं क्रमे आरब्धः भवति। तत्र मार्गसंस्कारगत्योः, नाम संस्कारगत्योः अर्थयो मार्ग इत्यपि भवति। अतः अस्य रूपाणि अधुना वदामः। लटिपरस्मैपदे मार्गयति, मार्गयतः, मार्गयन्ति, मार्गयसि, मार्गयथः, मार्गयथ, मार्गयामि, मार्गयावः, मार्गयामः। आत्मनेपदपक्षे मार्गयते, मार्गयेते, मार्गयन्ते, मार्गयसे, मार्गयेथे, मार्गयध्वे, मार्गये, मार्गयावहे, मार्गयामहे। ततः लीटि परस्मैपदपक्षे मार्गयाञ्चकार, मार्गयाञ्चक्रतुः, मार्गयाञ्चक्रुः, मार्गयाञ्चकर्थ, मार्गयाञ्चक्रतुः, मार्गयाञ्चक्र, मार्गयाञ्चकार, मार्गयाञ्चकर, मार्गयाञ्चक्रुव, मार्गयाञ्चकृम। भुवः अनुप्रयोगे मार्गयां बभूव, मार्गयां बभूवतुः, मार्गयां बभूवुः, मार्गयां बभूविथ, मार्गयां बभूवथुः, मार्गयां बभूव, मार्गयां बभूविव, मार्गयां बभूविम, मार्गयां बभूव, मार्गयां बभूविव, मार्गयां बभूविम। असः अनुप्रयोगे मार्गयामास, मार्गयामासतुः, मार्गयामासुः, मार्गयामासिथ, मार्गयामासथुः, मार्गयामास, मार्गयामास, मार्गयामासिव, मार्गयामासिम। आत्मनेपदपक्षे मार्गयाञ्चक्रे, मार्गयाञ्चक्राते, मार्गयाञ्चक्रिरे, मार्गयाञ्चकृषे, मार्गयाञ्चक्राथे, मार्गयाञ्चकृष्ठे, मार्गयाञ्चक्रे, मार्गयाञ्चकृवहे, मार्गयाञ्चकृमहे। लुटिपरस्मैपदपक्षे मार्गयिता, मार्गयितारौ, मार्गयितारः, मार्गयितासि, मार्गयितास्थः, मार्गयितास्थ, मार्गयितास्मि, मार्गयितास्वः, मार्गयितास्मः। आत्मनेपदपक्षे मार्गयिता, मार्गयितारौ, मार्गयितारः, मार्गयितासे, मार्गयितासाथे, मार्गयिताध्वे, मार्गयिताहे, मार्गयितास्वहे, मार्गयितास्महे। लृटिपरस्मैपदपक्षे मार्गयिष्यति, मार्गयिष्यतः, मार्गयिष्यन्ति, मार्गयिष्यसि, मार्गयिष्यत्थः, मार्गयिष्यथ, मार्गयिष्यामि, मार्गयिष्यावः, मार्गयिष्यामः। आत्मनेपदपक्षे मार्गयिष्यते, मार्गयिष्येते, मार्गयिष्यन्ते, मार्गयिष्यसे, मार्गयिष्येथे, मार्गयिष्यध्वे, मार्गयिष्ये, मार्गयिष्यावहे, मार्गयिष्यामहे। लोटिपरस्मैपदपक्षे मार्गयतु, मार्गयतात्, मार्गयतं, मार्गयन्तु, मार्गय, मार्गयत्तं, मार्गयत्ता,
मार्गयाणि मार्गयाव मार्गयाम आत्मनेपदपक्षे मार्गयतां मार्गयेतां मार्गयन्तां मार्गयस्व मार्गयेतां मार्गयध्वं मार्गयै मार्गयावहै मार्गयामहै। लङि परस्मैपदपक्षे अमार्गयत् अमार्गयताम् अमार्गयन् अमार्गयः अमार्गयतम् अमार्गयत अमार्गयम् अमार्गयाव अमार्गयाम आत्मनेपदपक्षे अमार्गयत अमार्गयेताम् अमार्गयन्त अमार्गयथाः अमार्गयेताम् अमार्गयध्वम् अमार्गये अमार्गयावहि अमार्गयामहि। विधिलिङ्गि परस्मैपदपक्षे मार्गयेत् मार्गयेयातां मार्गयेयुः मार्गयेः मार्गयेयेत् मार्गयेयाथां मार्गयेत् मार्गयेतां मार्गयेयुः मार्गयेः मार्गयेतं मार्गयेत मार्गयेयं मार्गयेव मार्गयेम आत्मनेपदपक्षे मार्गयेत मार्गयेयातां मार्गयेरन् मार्गयेथाः मार्गयेयाथां मार्गयेध्वं मार्गयेय मार्गयेवहि मार्गयेमहि। आशीलिङ्गि परस्मैपदपक्षे मार्ग्यात् मार्ग्यास्तां मार्ग्यासुः मार्ग्याः मार्ग्यास्तं मार्ग्यास्त मार्ग्यासं मार्ग्यास्व मार्ग्यास्म आत्मनेपदपक्षे मार्गयिषीष्ट मार्गयिषीयास्तां मार्गयिषीरन् मार्गयिषीष्ठाः मार्गयिषीयास्तां मार्गयिषीढ्वं मार्गयिषीय मार्गयिषीवहि मार्गयिषीमहि। लङि परस्मैपदपक्षे अममार्गत् अममार्गताम् अममार्गन् अममार्गः अममार्गतम् अममार्गत अममार्गम् अममार्गाव अममार्गाम आत्मनेपदपक्षे अममार्गत अममार्गेताम् अममार्गन्त अममार्गथाः अममार्गेताम् अममार्गध्वम् अममार्गे अममार्गावहि अममार्गामहि। लृङि परस्मैपदपक्षे अमार्गयिष्यत् अमार्गयिष्यताम् अमार्गयिष्यन् अमार्गयिष्यः अमार्गयिष्यतम् अमार्गयिष्यत अमार्गयिष्यम् अमार्गयिष्याव अमार्गयिष्याम आत्मनेपदपक्षे अमार्गयिष्यत अमार्गयिष्येताम् अमार्गयिष्यन्त अमार्गयिष्यथाः अमार्गयिष्येताम् अमार्गयिष्यध्वम् अमार्गयिष्ये अमार्गयिष्यावहि अमार्गयिष्यामहि इति अत्र रूपाणि भवन्ति। अग्रिमः कः धातुः इति पश्यामः। शुल्क अतिस्पर्शने इति। अतिस्पर्शनं नाम तदेव शुल्कस्य स्थापनं शुल्कस्य दानम् एतादृशे अर्थे अयं भवति धातुः। ण्यन्तस्तु शुल्की इति जायते, अतः तत्र लटि परस्मैपदपक्षे शुल्कयति शुल्कयतः शुल्कयन्ति शुल्कयसि शुल्कयत्थः शुल्कयथ शुल्कयामि शुल्कयावः शुल्कयामः आत्मनेपदपक्षे शुल्कयते शुल्कयेते शुल्कयन्ते शुल्कयसे शुल्कयेथे शुल्कयध्वे शुल्कये शुल्कयावहे शुल्कयामहे। लिटि परस्मैपदपक्षे शुल्कयाञ्चकार शुल्कयाञ्चक्रतुः शुल्कयाञ्चक्रुः शुल्कयाञ्चकर्थ शुल्कयाञ्चक्रतुः शुल्कयाञ्चक्र शुल्कयाञ्चकार शुल्कयाञ्चकर शुल्कयाञ्चकृव शुल्कयाञ्चकृम भुवः अनुप्रयोगे शुल्कयां बभूव शुल्कयां बभूवतुः शुल्कयां बभूवुः शुल्कयां बभूविथ शुल्कयां बभूवथुः शुल्कयां बभूव शुल्कयां बभूव शुल्कयां बभूविव शुल्कयां बभूविम असः अनुप्रयोगे शुल्कयामास शुल्कयामासतुः शुल्कयामासुः शुल्कयामासिथ शुल्कयामासथुः शुल्कयामास शुल्कयामास शुल्कयामासिव शुल्कयामासिम। आत्मनेपदपक्षे शुल्कयाञ्चक्रे शुल्कयाञ्चक्राते शुल्कयाञ्चक्रिरे शुल्कयाञ्चक्रुषे शुल्कयाञ्चक्राथे शुल्कयाञ्चकृढ्वे शुल्कयाञ्चक्रे शुल्कयाञ्चकृवहे शुल्कयाञ्चकृमहे। लुटि परस्मैपदपक्षे शुल्कयिता शुल्कयितारौ शुल्कयितारः शुल्कयितासि शुल्कयितास्थः शुल्कयितास्थ शुल्कयितास्मि शुल्कयितास्वः शुल्कयितास्मः। आत्मनेपदपक्षे शुल्कयिता शुल्कयितारौ शुल्कयितारः शुल्कयितासे शुल्कयितासाथे शुल्कयिताध्वे शुल्कयिताहे शुल्कयितास्वहे शुल्कयितास्महे। लृटि परस्मैपदपक्षे
शुल्कयिष्यति शुल्कयिष्यतः शुल्कयिष्यन्ति शुल्कयिष्यसि शुल्कयिष्यथः शुल्कयिष्यथा शुल्कयिष्यामि शुल्कयिष्यावः शुल्कयिष्यामः आत्मनेपदपक्षे शुल्कयिष्यते शुल्कयिष्येते शुल्कयिष्यन्ते शुल्कयिष्यसे शुल्कयिष्येथे शुल्कयिष्यध्वे शुल्कयिष्ये शुल्कयिष्यावहे शुल्कयिष्यामहे लोटि परस्मैपदपक्षे शुल्कयतु शुल्कयतात् शुल्कयतां शुल्कयन्तु शुल्कय शुल्कयतात् शुल्कयतं शुल्कयत शुल्कयानि शुल्कयाव शुल्कयाम आत्मनेपदपक्षे शुल्कयतां शुल्कयेतां शुल्कयन्तां शुल्कयस्व शुल्कयेतां शुल्कयध्वं शुल्कयै शुल्कयावहै शुल्कयामहै लङि परस्मैपदपक्षे अशुल्कयत् अशुल्कयताम् अशुल्कयन् अशुल्कयः अशुल्कयतम् अशुल्कयता अशुल्कयम् अशुल्कयाव अशुल्कयाम आत्मनेपदपक्षे अशुल्कयता अशुल्कयेताम् अशुल्कयन्त अशुल्कयथाः अशुल्कयेथाम् अशुल्कयध्वम् अशुल्कये अशुल्कयावहि अशुल्कयामहि विधिलिङ्गि परस्मैपदपक्षे शुल्कयेत् शुल्कयेतां शुल्कयेयुः शुल्कयेः शुल्कयेतं शुल्कयेत शुल्कयेयं शुल्कयेव शुल्कयेम आत्मनेपदपक्षे शुल्कयेत शुल्कयेयातां शुल्कयेरन् शुल्कयेथाः शुल्कयेयाथां शुल्कयेध्वं शुल्कयेय शुल्कयेवहि शुल्कयेमहि आशीर्लिङ्गि परस्मैपदपक्षे शुल्क्यात् शुल्क्यास्तां शुल्क्यासुः शुल्क्याः शुल्क्यास्तं शुल्क्यास्त शुल्क्यासं शुल्क्यास्व शुल्क्यास्म आत्मनेपदपक्षे शुल्कयिष्येष्ठ शुल्कयिष्यास्तां शुल्कयिषीरन् शुल्कयिष्येष्ठाः शुल्कयिष्यास्थां शुल्कयिषीढ्वं शुल्कयिष्येय शुल्कयिषीवहि शुल्कयिषीमहि लुङि परस्मैपदपक्षे अशुशुल्कत् अशुशुल्कताम् अशुशुल्कन् अशुशुल्कः अशुशुल्कतम् अशुशुल्कत अशुशुल्कम् अशुशुल्काव अशुशुल्काम आत्मनेपदपक्षे अशुशुल्कता अशुशुल्केताम् अशुशुल्कन्त अशुशुल्कथाः अशुशुल्केथाम् अशुशुल्कध्वम् अशुशुल्के अशुशुल्कावहि अशुशुल्कामहि लृङि परस्मैपदपक्षे अशुल्कयिष्यत् अशुल्कयिष्यताम् अशुल्कयिष्यन् अशुल्कयिष्यः अशुल्कयिष्यतम् अशुल्कयिष्यत अशुल्कयिष्यम् अशुल्कयिष्याव अशुल्कयिष्याम आत्मनेपदपक्षे अशुल्कयिष्यत अशुल्कयिष्येताम् अशुल्कयिष्यन्त अशुल्कयिष्यथाः अशुल्कयिष्येथाम् अशुल्कयिष्यध्वम् अशुल्कयिष्ये अशुल्कयिष्यावहि अशुल्कयिष्यामहि ततः अग्रे भवति धातुः चपि गत्यां गत्यर्थकः चम्पयति चम्पति नाम इदित् अस्ति अतः णिचः पाक्षिकत्वे अपि रूपाणि भवन्ति नाम पाक्षिकत्वे लिङ्गं भवति इदित्करणम् अस्तु इदित्वात्नुम् अण्यन्तः चम्पि इति धातुः सिद्धः भवति तत्र लटि परस्मैपदपक्षे चम्पयति चम्पयतः चम्पयन्ति चम्पयसि चम्पयथः चम्पयथः चम्पयामि चम्पयावः चम्पयामः आत्मनेपदपक्षे चम्पयते चम्पयेते चम्पयन्ते चम्पयसे चम्पयेथे चम्पयध्वे चम्पये चम्पयावहे चम्पयामहे लिटि परस्मैपदपक्षे चम्पयान् चकार चम्पयान् चक्रतुः चम्पयान् चक्रुः चम्पयान् चकर्थ चम्पयान् चक्रतुः चम्पयान् चक्र चम्पयान् चकार चम्पयान् चकर चम्पयान् चक्रुव चम्पयान् चक्रुम भुवः अनुप्रयोगे चम्पयां बभूव चम्पयां बभूवतुः चम्पयां बभूवुः चम्पयां बभूविथ चम्पयां बभूवथुः चम्पयां बभूव चम्पयां बभूव चम्पयां बभूविव चम्पयां बभूविम असः अनुप्रयोगे चम्पयामास चम्पयामासतुः चम्पयामासुः चम्पयामासिथ चम्पयामासथुः चम्पयामास चम्पयामास चम्पयामासिव चम्पयामासिम आत्मनेपदपक्षे चम्पयान् चक्रे चम्पयान् चक्राते चम्पयान् चक्रिरे चम्पयान् चकृषे चम्पयान् चक्राथे चम्पयान् चकृढ्वे चम्पयान् चक्रे चम्पयान् चक्रुवहे चम्पयान् चक्रुमहे ततः लुटि परस्मैपदपक्षे चम्पयिता चम्पयितारौ चम्पयितारः चम्पयितासि चम्पयितास्थः चम्पयितास्थ चम्पयितास्मि चम्पयितास्वः चम्पयितास्मः आत्मनेपदपक्षे चम्पयिता चम्पयितारौ चम्पयितारः चम्पयितासे चम्पयितासाथे चम्पयिताध्वे चम्पयिताहे चम्पयितास्वहे चम्पयितास्महे लृटि परस्मैपदपक्षे चम्पयिष्यति चम्पयिष्यतः चम्पयिष्यन्ति
चम्पयिष्यसि चम्पयिष्यथः चम्पयिष्यथ चम्पयिष्यामि चम्पयिष्यावः चम्पयिष्यामः आत्मनेपदपक्षे चम्पयिष्यते चम्पयिष्येते चम्पयिष्यन्ते चम्पयिष्यसे चम्पयिष्येथे चम्पयिष्यध्वे चम्पयिष्ये चम्पयिष्यावहे चम्पयिष्यामहे लोटि परस्मैपदपक्षे चम्पयतु चम्पयतात् चम्पयतां चम्पयन्तु चम्पय चम्पयतात् चम्पयतं चम्पयत चम्पयानि चम्पयाव चम्पयाम आत्मनेपदपक्षे चम्पयतां चम्पयेतां चम्पयन्तां चम्पयस्व चम्पयेतां चम्पयध्वं चम्पयै चम्पयावहै चम्पयामहै लङि परस्मैपदपक्षे अचम्पयत् अचम्पयताम् अचम्पयन् अचम्पयः अचम्पयतम् अचम्पयत अचम्पयम् अचम्पयाव अचम्पयाम आत्मनेपदपक्षे अचम्पयता अचम्पयेताम् अचम्पयन्त अचम्पयथाः अचम्पयेताम् अचम्पयध्वम् अचम्पये अचम्पयावहि अचम्पयामहि विधिलिङि परस्मैपदपक्षे चम्पयेत् चम्पयेतां चम्पयेयुः चम्पयेः चम्पयेतं चम्पयेत चम्पयेयं चम्पयेव चम्पयेम आत्मनेपदपक्षे चम्पयेत चम्पयेयातां चम्पयेरन् चम्पयेथाः चम्पयेयाथां चम्पयेध्वं चम्पयेय चम्पयेवहि चम्पयेमहि आशीर्लिङि परस्मैपदपक्षे चम्प्यात् चम्प्यास्तां चम्प्यासुः चम्प्याः चम्प्यास्तं चम्प्यास्थ चम्प्यासं चम्प्यास्व चम्प्यास्म आत्मनेपदपक्षे चम्पयिषीष्ट चम्पयिषीयास्तां चम्पयिषीरन् चम्पयिषीष्ठाः चम्पयिषीयास्तां चम्पयिषीढ्वं चम्पयिषीय चम्पयिषीवहि चम्पयिषीमहि लुङि परस्मैपदपक्षे अचचम्पत् अचचम्पताम् अचचम्पन् अचचम्पः अचचम्पतम् अचचम्पत अचचम्पम् अचचम्पाव अचचम्पाम आत्मनेपदपक्षे अचचम्पत अचचम्पेताम् अचचम्पन्त अचचम्पथाः अचचम्पेताम् अचचम्पध्वम् अचचम्पे अचचम्पावहि अचचम्पामहि लृङि परस्मैपदपक्षे अचम्पयिष्यत् अचम्पयिष्यताम् अचम्पयिष्यन् अचम्पयिष्यः अचम्पयिष्यतम् अचम्पयिष्यत अचम्पयिष्यम् अचम्पयिष्याव अचम्पयिष्याम आत्मनेपदपक्षे अचम्पयिष्यत अचम्पयिष्येताम् अचम्पयिष्यन्त अचम्पयिष्यथाः अचम्पयिष्येथाम् अचम्पयिष्यध्वम् अचम्पयिष्ये अचम्पयिष्यावहि अचम्पयिष्यामहि निजभावपक्षे लटि चम्पति चम्पतः चम्पन्ति चम्पसि चम्पथः चम्पथ चम्पामि चम्पावः चम्पामः लिटि चचम्प चचम्पतुः चचम्पुः चचम्पिथ चचम्पथुः चचम्प चचम्प चचम्पिव चचम्पिम लुटि चम्पिता चम्पितारौ चम्पितारः चम्पितासि चम्पितास्थः चम्पितास्थ चम्पितास्मि चम्पितास्वः चम्पितास्मः लृटि चम्पिष्यति चम्पिष्यतः चम्पिष्यन्ति चम्पिष्यसि चम्पिष्यत्थः चम्पिष्यथ चम्पिष्यामि चम्पिष्यावः चम्पिष्यामः लोटि चम्पतु चम्पतात् चम्पतां चम्पन्तु चम्पचम्पतात् चम्पतं चम्पत चम्पानि चम्पाव चम्पाम लङि अचम्पत् अचम्पताम् अचम्पन् अचम्पः अचम्पतम् अचम्पत अचम्पम् अचम्पाव अचम्पाम विधिलिङि चम्पेत् चम्पेतां चम्पेयुः चम्पेः चम्पेतं चम्पेत चम्पेयं चम्पेव चम्पेम आशीर्लिङि चम्प्यात् चम्प्यास्तां चम्प्यासुः चम्प्याः चम्प्यास्तं चम्प्यास्त चम्प्यासं चम्प्यास्व चम्प्यास्म लुङि अचम्पीत् अचम्पिष्टाम् अचम्पिषुः अचम्पीः अचम्पिष्टम् अचम्पिष्ट अचम्पिषम् अचम्पिष्व अचम्पिष्म लृङि अचम्पिष्यत् अचम्पिष्यताम् अचम्पिष्यन् अचम्पिष्यः अचम्पिष्यतम् अचम्पिष्यत अचम्पिष्यम् अचम्पिष्याव अचम्पिष्याम इति इमानि रूपाणि भवन्ति अग्रे धातुः भवति क्षपि क्षान्त्यां क्षान्त्यर्थे अयं धातुः भवति क्षम्पयति तिर्णिजः पक्षे क्षम्पति तिर्णिजभावपक्षे च रूपं दत्तं वर्तते अस्तु लटि परस्मैपदे णिज् पक्षे क्षम्यति क्षम्पयति क्षम्पयतः क्षम्पयन्ति क्षम्पयसि क्षम्पयत्थः क्षम्पयथ क्षम्पयामि क्षम्पयावः क्षम्पयामः आत्मनेपदपक्षे क्षम्पयते क्षम्पयेते क्षम्पयन्ते क्षम्पयसे क्षम्पयेथे क्षम्पयध्वे क्षम्पये क्षम्पयावहे क्षम्पयामहे लिटि परस्मैपदपक्षे क्षम्पयाञ्चकार क्षम्पयाञ्चक्रतुः क्षम्पयाञ्चक्रुः क्षम्पयाञ्चकर्थ
क्षम्पयान् चक्रथुः क्षम्पयान् चक्र क्षम्पयान् चकार क्षम्पयान् चकर क्षम्पयान् चकृप क्षम्पयान् चकृम। ततः आत्मनेपदपक्षे नैव भुवः अनुप्रयोगे क्षम्पयां बभूव क्षम्पयां बभूवतुः क्षम्पयां बभूवुः क्षम्पयां बभूविथ क्षम्पयां बभूवथुः क्षम्पयां बभूव क्षम्पयां बभूव क्षम्पयां बभूविव क्षम्पयां बभूविम। असः अनुप्रयोगे क्षम्पयामास क्षम्पयामासतुः क्षम्पयामासुः क्षम्पयामासिथ क्षम्पयामासथुः क्षम्पयामास क्षम्पयामास क्षम्पयामासिव क्षम्पयामासिम। आत्मनेपदपक्षे क्षम्पयान् चक्रे क्षम्पयान् चक्राते क्षम्पयान् चक्रिरे क्षम्पयान् चकृषे क्षम्पयान् चक्राथे क्षम्पयान् चकृड्भे क्षम्पयान् चक्रे क्षम्पयान् चकृभे क्षम्पयान् चकृमहे। ततः लुटि परस्मैपदपक्षे क्षम्पयिता क्षम्पयितारौ क्षम्पयितारः क्षम्पयितासि क्षम्पयितास्तः क्षम्पयितास्थः क्षम्पयितास्मि क्षम्पयितास्वः क्षम्पयितास्मः। ततः लुटि आत्मनेपदपक्षे क्षम्पयिता क्षम्पयितारौ क्षम्पयितारः क्षम्पयितासे क्षम्पयितासाथे क्षम्पयिताध्वे क्षम्पयिताहे क्षम्पयितास्वहे क्षम्पयितास्महे। लृटि परस्मैपदपक्षे क्षम्पयिष्यति क्षम्पयिष्यतः क्षम्पयिष्यन्ति क्षम्पयिष्यसि क्षम्पयिष्यथः क्षम्पयिष्यथः क्षम्पयिष्यामि क्षम्पयिष्यावः क्षम्पयिष्यामः। आत्मनेपदपक्षे क्षम्पयिष्यते क्षम्पयिष्येते क्षम्पयिष्यन्ते क्षम्पयिष्यसे क्षम्पयिष्येथे क्षम्पयिष्यध्वे क्षम्पयिष्ये क्षम्पयिष्यावहे क्षम्पयिष्यामहे। लोटि परस्मैपदपक्षे क्षम्पयतु क्षम्पयतात् क्षम्पयतां क्षम्पयन्तु क्षम्पय क्षम्पयतात् क्षम्पयतं क्षम्पयता क्षम्पयाणि क्षम्पयाणि अणत्वं भविष्यति क्षम्पयाणि क्षम्पयाव क्षम्पयाम। आत्मनेपदपक्षे क्षम्पयतां क्षम्पयेतां क्षम्पयन्तां क्षम्पयस्व क्षम्पयेथां क्षम्पयध्वं क्षम्पयै क्षम्पयावहै क्षम्पयामहै। लङि परस्मैपदपक्षे अक्षम्पयत् अक्षम्पयताम् अक्षम्पयन् अक्षम्पयः अक्षम्पयतम् अक्षम्पयत अक्षम्पयम् अक्षम्पयाव अक्षम्पयाम। आत्मनेपदपक्षे अक्षम्पयत अक्षम्पयेताम् अक्षम्पयन्त अक्षम्पयथाः अक्षम्पयेथाम् अक्षम्पयध्वम् अक्षम्पये अक्षम्पयावहि अक्षम्पयामहि। विधिलिङ्गि परस्मैपदपक्षे क्षम्पयेत् क्षम्पयेतां क्षम्पयेयुः क्षम्पयेः क्षम्पयेतां क्षम्पयेतं क्षम्पयेत क्षम्पयेयं क्षम्पयेव क्षम्पयेम। आत्मनेपदपक्षे क्षम्पयेत क्षम्पयेयातां क्षम्पयेरन् क्षम्पयेथाः क्षम्पयेयाथां क्षम्पयेध्वं क्षम्पयेय क्षम्पयेवहि क्षम्पयेमहि। विधिलिङ्गि नैव आशीर्लिङ्गि परस्मैपदपक्षे क्षम्प्यात् क्षम्प्यास्तां क्षम्प्यासुः क्षम्प्याः क्षम्प्यास्तं क्षम्प्यास्ता क्षम्प्यासं क्षम्प्यास्व क्षम्प्यास्म। आत्मनेपदपक्षे क्षम्पयिषीष्ट क्षम्पयिषीयास्तां क्षम्पयिषीरन् क्षम्पयिषीष्ठाः क्षम्पयिषीयास्थां क्षम्पयिषीढ्वं क्षम्पयिषीय क्षम्पयिषीवहि क्षम्पयिषीमहि। लुङि परस्मैपदपक्षे अचक्षम्पत् अचक्षम्पताम् अचक्षम्पन् अचक्षम्पः अचक्षम्पतम् अचक्षम्पत अचक्षम्पम् अचक्षम्पाव अचक्षम्पाम। आत्मनेपदपक्षे अचक्षम्पत अचक्षम्पेताम् अचक्षम्पन्त अचक्षम्पथाः अचक्षम्पेथाम् अचक्षम्पध्वम् अचक्षम्पे अचक्षम्पावहि अचक्षम्पामहि। इति लुङि। लृङि परस्मैपदपक्षे अक्षम्पयिष्यत् अक्षम्पयिष्यताम् अक्षम्पयिष्यन् अक्षम्पयिष्यः अक्षम्पयिष्यतम् अक्षम्पयिष्यत अक्षम्पयिष्यम् अक्षम्पयिष्याव अक्षम्पयिष्याम। आत्मनेपदपक्षे अक्षम्पयिष्यत अक्षम्पयिष्येताम् अक्षम्पयिष्यन्त अक्षम्पयिष्यथाः अक्षम्पयिष्येथाम् अक्षम्पयिष्यध्वम् अक्षम्पयिष्ये अक्षम्पयिष्यावहि अक्षम्पयिष्यामहि। ततः णिजभावपक्षे लटि क्षम्पति क्षम्पतः क्षम्पन्ति क्षम्पसि क्षम्पथः क्षम्पथः क्षम्पामि क्षम्पावः क्षम्पामः। लिटि चक्षम्प चक्षम्पतुः चक्षम्पुः चक्षम्पिथ चक्षम्पथुः चक्षम्प चक्षम्प चक्षम्पिव चक्षम्पिम। लुटि
क्षम्पिता क्षम्पितारौ क्षम्पितारः क्षम्पितासि क्षम्पितास्थः क्षम्पितास्था क्षम्पितास्मि क्षम्पितास्वः क्षम्पितास्मः लृटि क्षम्पिष्यति क्षम्पिष्यतः क्षम्पिष्यन्ति क्षम्पिष्यसि क्षम्पिष्यथः क्षम्पिष्यथा क्षम्पिष्यामि क्षम्पिष्यावः क्षम्पिष्यामः लोटि क्षम्पतु क्षम्पतात् क्षम्पतां क्षम्पन्तु क्षम्पतात् क्षम्पतं क्षम्पत क्षम्पानि क्षम्पाव क्षम्पाम लङि अक्षम्पत् अक्षम्पताम् अक्षम्पन् अक्षम्पः अक्षम्पतम् अक्षम्पत अक्षम्पम् अक्षम्पाव अक्षम्पाम विधिलिङि क्षम्पेत् क्षम्पेतां क्षम्पेयुः क्षम्पेः क्षम्पेतं क्षम्पेत क्षम्पेयं क्षम्पेव क्षम्पेम आशीर्लिङि क्षम्प्यात् क्षम्प्यास्तां क्षम्प्यासुः क्षम्प्याः क्षम्प्यास्तं क्षम्प्यास्ता क्षम्प्यासं क्षम्प्यास्व क्षम्प्यास्म लुङि अक्षम्पीत् अक्षम्पिष्टाम् अक्षम्पिषुः अक्षम्पीः अक्षम्पिष्टम् अक्षम्पिष्ट अक्षम्पिषम् अक्षम्पिष्व अक्षम्पिष्म लृङि अक्षम्पिष्यत् अक्षम्पिष्यताम् अक्षम्पिष्यन् अक्षम्पिष्यः अक्षम्पिष्यतम् अक्षम्पिष्यत अक्षम्पिष्यम् अक्षम्पिष्याव अक्षम्पिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः वर्तते क्षजि कृच्छ्रजीवने नाम कष्टमयं जीवनं तादृशे अर्थे अयं धातुः भवति। अस्य तद् इदित्वान्नं णिचि सति क्षञ्जि इति धातुः जायते। अतः लटिपरस्मैपदपक्षे प्रकृते क्षञ्जयति क्षञ्जयतः क्षञ्जयन्ति क्षञ्जयसि क्षञ्जयथः क्षञ्जयथ क्षञ्जयामि क्षञ्जयावः क्षञ्जयामः आत्मनेपदपक्षे क्षञ्जयते क्षञ्जयेते क्षञ्जयन्ते क्षञ्जयसे क्षञ्जयेथे क्षञ्जयध्वे क्षञ्जये क्षञ्जयावहे क्षञ्जयामहे। ततः लिटि परस्मैपदपक्षे क्षञ्जयाञ्चकार क्षञ्जयाञ्चक्रतुः क्षञ्जयाञ्चक्रुः क्षञ्जयाञ्चकर्थ क्षञ्जयाञ्चक्रतुः क्षञ्जयाञ्चक्र उत्तमपुरुषे क्षञ्जयाञ्चकार क्षञ्जयाञ्चकर क्षञ्जयाञ्चकृप क्षञ्जयाञ्चकृम भुवः अनुप्रयोगे क्षञ्जयां बभूव क्षञ्जयां बभूवतुः क्षञ्जयां बभूवुः क्षञ्जयां बभूविध क्षञ्जयां बभूवथुः क्षञ्जयां बभूव क्षञ्जयां बभूव क्षञ्जयां बभूविव क्षञ्जयां बभूविम असः अनुप्रयोगे क्षञ्जयामास क्षञ्जयामासतुः क्षञ्जयामासुः क्षञ्जयामासिथ क्षञ्जयामासतुः क्षञ्जयामास क्षञ्जयामास क्षञ्जयामासिव क्षञ्जयामासिम लुटिपरस्मैपदपक्षे क्षञ्जयिता क्षञ्जयितारौ क्षञ्जयितारः क्षञ्जयितासि क्षञ्जयितास्थः क्षञ्जयितास्था क्षञ्जयितास्मि क्षञ्जयितास्वः क्षञ्जयितास्मः आत्मनेपदपक्षे क्षञ्जयिता क्षञ्जयितारौ क्षञ्जयितारः क्षञ्जयितासे क्षञ्जयितासाथे क्षञ्जयिताध्वे क्षञ्जयिताहे क्षञ्जयितास्वहे क्षञ्जयितास्महे लृटिपरस्मैपदपक्षे क्षञ्जयिष्यति क्षञ्जयिष्यतः क्षञ्जयिष्यन्ति क्षञ्जयिष्यसि क्षञ्जयिष्यथः क्षञ्जयिष्यथ क्षञ्जयिष्यामि क्षञ्जयिष्यावः क्षञ्जयिष्यामः आत्मनेपदपक्षे क्षञ्जयिष्यते क्षञ्जयिष्येते क्षञ्जयिष्यन्ते क्षञ्जयिष्यसे क्षञ्जयिष्येथे क्षञ्जयिष्यध्वे क्षञ्जयिष्ये क्षञ्जयिष्यावहे क्षञ्जयिष्यामहे लोटिपरस्मैपदपक्षे क्षञ्जयतु क्षञ्जयतात् क्षञ्जयतां क्षञ्जयन्तु क्षञ्जय क्षञ्जयतात् क्षञ्जयतं क्षञ्जयत क्षञ्जयानि क्षञ्जयाव क्षञ्जयाम आत्मनेपदपक्षे क्षञ्जयतां क्षञ्जयेतां क्षञ्जयन्तां क्षञ्जयस्व क्षञ्जयेथां क्षञ्जयध्वं क्षञ्जयै क्षञ्जयावहै क्षञ्जयामहै लङि परस्मैपदपक्षे अक्षञ्जयत् अक्षञ्जयताम् अक्षञ्जयन् अक्षञ्जयः अक्षञ्जयतम् अक्षञ्जयत अक्षञ्जयम् अक्षञ्जयाव अक्षञ्जयाम आत्मनेपदपक्षे अक्षञ्जयत अक्षञ्जयेताम् अक्षञ्जयन्त अक्षञ्जयथाः अक्षञ्जयेथाम् अक्षञ्जयध्वम् क्षञ्जये अक्षञ्जयावहि अक्षञ्जयामहि विधिलिङि परस्मैपदपक्षे क्षञ्जयेत् क्षञ्जयेतां क्षञ्जयेयुः क्षञ्जयेः क्षञ्जयेतं क्षञ्जयेत क्षञ्जयेयं क्षञ्जयेव क्षञ्जयेम आत्मनेपदपक्षे क्षञ्जयेत क्षञ्जयेयातां क्षञ्जयेयुः नैव क्षञ्जयेरन् क्षञ्जयेथाः क्षञ्जयेयाथां क्षञ्जयेध्वं क्षञ्जयेय क्षञ्जयेवहि क्षञ्जयेमहि
आशीलिङ्गि परस्मैपदपक्षे क्षञ्जात् क्षञ्जास्तां क्षञ्जासुः क्षञ्जाः क्षञ्जास्तं क्षञ्जास्ता क्षञ्जासं क्षञ्जास्व क्षञ्जास्म। आत्मनेपदपक्षे क्षञ्जयिषीष्ट क्षञ्जयिषीयास्तां क्षञ्जयिषीरन् क्षञ्जयिषीष्ठाः क्षञ्जयिषीयास्तां क्षञ्जयिषीढ्वं क्षञ्जयिषीय क्षञ्जयिषीवहि क्षञ्जयिषीमहि। लुङि परस्मैपदपक्षे अचक्षञ्जत् अचक्षञ्जत् अचक्षञ्जताम् अचक्षञ्जन् अचक्षञ्जः अचक्षञ्जतम् अचक्षञ्जत अचक्षञ्जम् अचक्षञ्जाव अचक्षञ्जाम। आत्मनेपदपक्षे अचक्षञ्जता अचक्षञ्जेताम् अचक्षञ्जन्त अचक्षञ्जथाः अचक्षञ्जेथाम् अचक्षञ्जध्वम् अचक्षञ्जे अचक्षञ्जावहि अचक्षञ्जामहि। लृङि परस्मैपदपक्षे अक्षञ्जयिष्यत् अक्षञ्जयिष्यताम् अक्षञ्जयिष्यन् अक्षञ्जयिष्यथाः अक्षञ्जयिष्यतम् अक्षञ्जयिष्यत अक्षञ्जयिष्यम् अक्षञ्जयिष्याव अक्षञ्जयिष्याम। आत्मनेपदपक्षे अक्षञ्जयिष्यत अक्षञ्जयिष्येताम् अक्षञ्जयिष्यन्त अक्षञ्जयिष्यथाः अक्षञ्जयिष्येथाम् अक्षञ्जयिष्यध्वम् अक्षञ्जयिष्ये अक्षञ्जयिष्यावहि अक्षञ्जयिष्यामहि इति णिच् पक्षे। अधुना निजभावपक्षे लटि क्षञ्जति क्षञ्जतः क्षञ्जन्ति क्षञ्जसि क्षञ्जथः क्षञ्जथः क्षञ्जामि क्षञ्जावः क्षञ्जामः लिटि चक्षञ्ज चक्षञ्जतुः चक्षञ्जुः चक्षञ्जिथ चक्षञ्जथुः चक्षञ्ज चक्षञ्ज चक्षञ्जिव चक्षञ्जिम लुटि क्षञ्जिता क्षञ्जितारौ क्षञ्जितारः क्षञ्जितासि क्षञ्जितास्थः क्षञ्जितास्थ क्षञ्जितास्मि क्षञ्जितास्वः क्षञ्जितास्मः लृटि क्षञ्जिष्यति क्षञ्जिष्यतः क्षञ्जिष्यन्ति क्षञ्जिष्यसि क्षञ्जिष्यथः क्षञ्जिष्यथा क्षञ्जिष्यामि क्षञ्जिष्यावः क्षञ्जिष्यामः लोटि क्षञ्जतु क्षञ्जतात् क्षञ्जतां क्षञ्जन्तु क्षञ्ज क्षञ्जतात् क्षञ्जतं क्षञ्जत क्षञ्जानि क्षञ्जाव क्षञ्जाम लङि अक्षञ्जत् अक्षञ्जताम् अक्षञ्जन् अक्षञ्जः अक्षञ्जतम् अक्षञ्जत अक्षञ्जम् अक्षञ्जाव अक्षञ्जाम विधिलिङि क्षञ्जेत् क्षञ्जेतां क्षञ्जेयुः क्षञ्जेः क्षञ्जेतं क्षञ्जेत क्षञ्जेयं क्षञ्जेव क्षञ्जेम आशीलिङि क्षञ्ज्यात् क्षञ्ज्यास्तां क्षञ्ज्यासुः क्षञ्ज्याः क्षञ्ज्यास्तं क्षञ्ज्यास्ता क्षञ्ज्यासं क्षञ्ज्यास्व क्षञ्ज्यास्म लुङि अक्षञ्जीत् अक्षञ्जिष्टाम् अक्षञ्जिषुः अक्षञ्जीः अक्षञ्जिष्टम् अक्षञ्जिष्टा अक्षञ्जिषम् अक्षञ्जिष्व अक्षञ्जिष्म लृङि अक्षञ्जिष्यत् अक्षञ्जिष्यताम् अक्षञ्जिष्यन् अक्षञ्जिष्यः अक्षञ्जिष्यतम् अक्षञ्जिष्यत अक्षञ्जिष्यम् अक्षञ्जिष्याव अक्षञ्जिष्याम इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः दृश्यते श्वर्तगत्यां गत्यर्थकः श्वर्त श्वभ्र च इति धातुद्वयमस्ति। आदौ श्वर्त इत्यस्य रूपाणि वदामः। तत्र ण्यन्तः श्वर्ति इति धातुः सिद्ध्यति। तस्य लटि परस्मैपदपक्षे श्वर्तयति श्वर्तयतः श्वर्तयन्ति श्वर्तयसि श्वर्तयथः श्वर्तयथ श्वर्तयामि श्वर्तयावः श्वर्तयामः। आत्मनेपदपक्षे श्वर्तयते श्वर्तयेते श्वर्तयन्ते श्वर्तयसे श्वर्तयेथे श्वर्तयध्वे श्वर्तये श्वर्तयावहे श्वर्तयामहे। ततः लिटि श्वर्तयाञ्चकार श्वर्तयाञ्चकृतुः श्वर्तयाञ्चक्रुः श्वर्तयाञ्चकर्थ श्वर्तयाञ्चकृत्थुः श्वर्तयाञ्चक्र श्वर्तयाञ्चकार श्वर्तयाञ्चकर श्वर्तयाञ्चकृव श्वर्तयाञ्चकृम। भुवः अनुप्रयोगे श्वर्तयां बभूव श्वर्तयां बभूवतुः श्वर्तयां बभूवुः श्वर्तयां बभूविथ श्वर्तयां बभूवथुः श्वर्तयां बभूव श्वर्तयां बभूव श्वर्तयां बभूविव श्वर्तयां बभूविम। असः अनुप्रयोगे श्वर्तयामास श्वर्तयामासतुः श्वर्तयामासुः श्वर्तयामासिथ श्वर्तयामासथुः श्वर्तयामास श्वर्तयामास श्वर्तयामासिव श्वर्तयामासिम। आत्मनेपदपक्षे श्वर्तयाञ्चक्रे श्वर्तयाञ्चक्राते श्वर्तयाञ्चक्रिरे श्वर्तयाञ्चक्रे
चक्रुषे श्वर्तयान चक्राथे श्वर्तयान चक्रुड्ढे श्वर्तयान चक्रे श्वर्तयान चक्रुवहे श्वर्तयान चक्रुमहे। ततः लुटि परस्मैपदपक्षे श्वर्तयिता श्वर्तयितारौ श्वर्तयितारः श्वर्तयितासे श्वर्तयितासि श्वर्तयितास्थः श्वर्तयितास्था श्वर्तयितास्मि श्वर्तयितास्वः श्वर्तयितास्मः। ततः आत्मनेपदपक्षे श्वर्तयिता श्वर्तयितारौ श्वर्तयितारः श्वर्तयितासे श्वर्तयितासाथे श्वर्तयिताध्वे श्वर्तयिताहे श्वर्तयितास्वहे श्वर्तयितास्महे। लृटि परस्मैपदपक्षे श्वर्तयिष्यति श्वर्तयिष्यतः श्वर्तयिष्यन्ति श्वर्तयिष्यसि श्वर्तयिष्यथः श्वर्तयिष्यथ श्वर्तयिष्यामि श्वर्तयिष्यावः श्वर्तयिष्यामः। आत्मनेपदपक्षे श्वर्तयिष्यति श्वर्तयिष्यतः श्वर्तयिष्यन्ति श्वर्तयिष्यसि श्वर्तयिष्यथः श्वर्तयिष्यथ श्वर्तयिष्यामि श्वर्तयिष्यावः श्वर्तयिष्यामः। आत्मनेपदपक्षे श्वर्तयिष्यते श्वर्तयिष्येते श्वर्तयिष्यन्ते श्वर्तयिष्यसे श्वर्तयिष्येथे श्वर्तयिष्यध्वे श्वर्तयिष्ये श्वर्तयिष्यावहे श्वर्तयिष्यामहे। लोटि परस्मैपदपक्षे श्वर्तयतु श्वर्तयतात् श्वर्तयतां श्वर्तयन्तु श्वर्तय श्वर्तयतात् श्वर्तयतं श्वर्तयत श्वर्तयानि श्वर्तयाव श्वर्तयाम। आत्मनेपदपक्षे श्वर्तयतां श्वर्तयेतां श्वर्तयन्तां श्वर्तयस्व श्वर्तयेथां श्वर्तयध्वं श्वर्तयै श्वर्तयावहै श्वर्तयामहै। लङि परस्मैपदपक्षे अश्वर्तयत् अश्वर्तयताम् अश्वर्तयन् अश्वर्तयः अश्वर्तयतम् अश्वर्तयता अश्वर्तयम् अश्वर्तयाव अश्वर्तयाम। आत्मनेपदपक्षे अश्वर्तयत अश्वर्तयेताम् अश्वर्तयन्त अश्वर्तयथाः अश्वर्तयेथाम् अश्वर्तयध्वम् अश्वर्तये अश्वर्तयावहि अश्वर्तयामहि। विधिलिङि परस्मैपदपक्षे श्वर्तयेत् श्वर्तयेताम् श्वर्तयेयुः श्वर्तयेः श्वर्तयेतं श्वर्तयेत श्वर्तयेयं श्वर्तयेव श्वर्तयेम। आत्मनेपदपक्षे श्वर्तयेत श्वर्तयेयातां श्वर्तयेरन् श्वर्तयेथाः श्वर्तयेयाथां श्वर्तयेध्वं श्वर्तयेय श्वर्तयेवहि श्वर्तयेमहि। आशीलिङि परस्मैपदपक्षे श्वर्त्यात् श्वर्त्यास्तां श्वर्त्यासुः श्वर्त्याः श्वर्त्यास्तं श्वर्त्यास्त श्वर्त्यासं श्वर्त्यास्व श्वर्त्यास्म। ततः लङि परस्मैपदपक्षे नैव लुङि परस्मैपदपक्षे अशश्वर्तत् अशश्वर्तताम् अशश्वर्तन् अशश्वर्तथाः अशश्वर्तथाम् अशश्वर्ततम् अशश्वर्तत अशश्वर्तम् अशश्वर्ताव अशश्वर्ताम। आत्मनेपदपक्षे अशश्वर्तत अशश्वर्तेताम् अशश्वर्तन्त अशश्वर्तथाः अशश्वर्तेथाम् अशश्वर्तध्वम् अशश्वर्ते अशश्वर्तावहि अशश्वर्तामहि। लृङि परस्मैपदपक्षे अश्वर्तयिष्यत् अश्वर्तयिष्यताम् अश्वर्तयिष्यन् अश्वर्तयिष्यः अश्वर्तयिष्यतम् अश्वर्तयिष्यत अश्वर्तयिष्यम् अश्वर्तयिष्याव अश्वर्तयिष्याम। आत्मनेपदपक्षे अश्वर्तयिष्यत अश्वर्तयिष्येताम् अश्वर्तयिष्यन्त अश्वर्तयिष्यथाः अश्वर्तयिष्येथाम् अश्वर्तयिष्यध्वम् अश्वर्तयिष्ये अश्वर्तयिष्यावहि अश्वर्तयिष्यामहि। अत्रैव श्वभ्र इत्यपि भवति इति उच्यमानमस्ति। ततः नाम गत्यर्थकेषु श्वभ्र इत्यपि भवति। अस्य ण्यन्तः श्वभ्रि इति धातुः भवति। लटि परस्मैपदपक्षे श्वभ्रयति श्वभ्रयतः श्वभ्रयन्ति श्वभ्रयसि श्वभ्रयथः श्वभ्रयथ श्वभ्रयामि श्वभ्रयावः श्वभ्रयामः। आत्मनेपदपक्षे श्वभ्रयते श्वभ्रयेते श्वभ्रयन्ते श्वभ्रयसे श्वभ्रयेथे श्वभ्रयध्वे शुभ्रये शुभ्रयावहि शुभ्रयावहे शुभ्रयामहे। लिटि शुभ्रयाञ्चकार शुभ्रयाञ्चक्रतुः शुभ्रयाञ्चक्रुः
शुभ्रयान् चकर्थ शुभ्रयान् चक्रथुः शुभ्रयान् चक्र शुभ्रयान् चकार शुभ्रयान् चकर शुभ्रयान् चक्रुव शुभ्रयान् चक्रुम। ततः भुवः अनुप्रयोगे शुभ्रयां बभूव शुभ्रयां बभूवतुः शुभ्रयां बभूवुः शुभ्रयां बभूविथ शुभ्रयां बभूवथुः शुभ्रयां बभूव शुभ्रयां बभूव शुभ्रयां बभूविव शुभ्रयां बभूविम। असः अनुप्रयोगे शुभ्रयामास शुभ्रयामासतुः शुभ्रयामासुः शुभ्रयामासिथ शुभ्रयामासतुः शुभ्रयामास शुभ्रयामास शुभ्रयामासिव शुभ्रयामासिम। ततः अग्रे आत्मनेपदपक्षे शुभ्रयां चक्रे शुभ्रयां चक्राते शुभ्रयां चक्रिरे शुभ्रयां चक्रिषे शुभ्रयां चक्राथे शुभ्रयां चक्रिध्वे शुभ्रयां चक्रे शुभ्रयां चक्रुवहे शुभ्रयां चक्रुमहे। लूटि परस्मैपदपक्षे शुभ्रयिता शुभ्रयितारौ शुभ्रयितारः शुभ्रयितासि शुभ्रयितास्तः शुभ्रयितास्था शुभ्रयितास्मि शुभ्रयितास्वः शुभ्रयितास्मः। आत्मनेपदपक्षे शुभ्रयिता शुभ्रयितारौ शुभ्रयितारः शुभ्रयितासे शुभ्रयितासाथे शुभ्रयिताध्वे शुभ्रयिताहे शुभ्रयितास्वहे शुभ्रयितास्महे। लृटि परस्मैपदपक्षे शुभ्रयिष्यति शुभ्रयिष्यतः शुभ्रयिष्यन्ति शुभ्रयिष्यसि शुभ्रयिष्यथः शुभ्रयिष्यथ शुभ्रयिष्यामि शुभ्रयिष्यावः शुभ्रयिष्यामः। आत्मनेपदपक्षे शुभ्रयिष्यते शुभ्रयिष्येते शुभ्रयिष्यन्ते शुभ्रयिष्यसे शुभ्रयिष्येथे शुभ्रयिष्यध्वे शुभ्रयिष्ये शुभ्रयिष्यावहे शुभ्रयिष्यामहे। ततः लोटि परस्मैपदपक्षे शुभ्रयतु शुभ्रयतात् शुभ्रयतां शुभ्रयन्तु शुभ्रय शुभ्रयतात् शुभ्रयतं शुभ्रयत शुभ्रयाणि शुभ्रयाव शुभ्रयाम। आत्मनेपदपक्षे शुभ्रयतां शुभ्रयेतां शुभ्रयन्तां शुभ्रयस्व शुभ्रयेथां शुभ्रयध्वं शुभ्रयै शुभ्रयावहै शुभ्रयामहै। लङि परस्मैपदपक्षे अश्वभ्रयत् अश्वभ्रयताम् अश्वभ्रयन् अश्वभ्रयः अश्वभ्रयतम् अश्वभ्रयत अश्वभ्रयम् अश्वभ्रयाव अश्वभ्रयाम। आत्मनेपदपक्षे अश्वभ्रयत अश्वभ्रयेताम् अश्वभ्रयन्त अश्वभ्रयथाः अश्वभ्रयेथाम् अश्वभ्रयध्वम् अश्वभ्रये अश्वभ्रयावहि अश्वभ्रयामहि। विधिलिङि परस्मैपदपक्षे शुभ्रयेत् शुभ्रयेतां शुभ्रयेयुः शुभ्रयेः शुभ्रयेतं शुभ्रयेत शुभ्रयेयं शुभ्रयेव शुभ्रयेम। आत्मनेपदपक्षे शुभ्रयेत शुभ्रयेयातां शुभ्रयेरन् शुभ्रयेथाः शुभ्रयेयाथां शुभ्रयेध्वं शुभ्रयेय शुभ्रयेवहि शुभ्रयेमहि। आशीर्लिङि परस्मैपदपक्षे शुभ्रयात् शुभ्रयास्तां शुभ्रयासुः शुभ्रयाः शुभ्रयास्तं शुभ्रयास्ता शुभ्रयासं शुभ्रयास्व शुभ्रयास्म। आत्मनेपदपक्षे शुभ्रैषीष्ट शुभ्रैषीयास्तां शुभ्रैषीरन् शुभ्रैषीष्ठाः शुभ्रैषीयास्थां शुभ्रैषीढ्वं शुभ्रैषीय शुभ्रैषीवहि शुभ्रैषीमहि। ततः लुङि परस्मैपदपक्षे अशश्वभ्रत् अशश्वभ्रताम् अशश्वभ्रन् अशश्वभ्रः अशश्वभ्रतम् अशश्वभ्रत अशश्वभ्रम् अशश्वभ्राव अशश्वभ्राम। आत्मनेपदपक्षे अशश्वभ्रत अशश्वभ्रेताम् अशश्वभ्रन्त अशश्वभ्रथाः अशश्वभ्रेथाम् अशश्वभ्रध्वम्
अशश्वभ्रे अशश्वभ्रावहि अशश्वभ्रामहि। लृङि परस्मैपदपक्षे अश्वभ्रयिष्यत् अश्वभ्रयिष्यताम् अश्वभ्रयिष्यन् अश्वभ्रयिष्यः अश्वभ्रयिष्यतम् अश्वभ्रयिष्यता अश्वभ्रयिष्यः अश्वभ्रयिष्यतम् अश्वभ्रयिष्यत अश्वभ्रयिष्यम् अश्वभ्रयिष्याव अश्वभ्रयिष्याम। लृङि आत्मनेपदपक्षे अश्वभ्रयिष्यत अश्वभ्रयिष्येताम् अश्वभ्रयिष्यन्त अश्वभ्रयिष्यथाः अश्वभ्रयिष्येथाम् अश्वभ्रयिष्यध्वम् अश्वभ्रयिष्ये अश्वभ्रयिष्यावहि अश्वभ्रयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः दृश्यते ज्ञपमिच्चा इति। व्याख्याता कथयति ज्ञपमिच्च इति। ज्ञपधातुः णिचन् लभते मित् संज्ञश्च इत्यर्थः। नाम ज्ञप मित् संज्ञः अपि भवति। नाम मित्वातिदेशः अत्र धातुपाठे एव कृतः वर्तते। मित्वकार्यभागिति वा, नाम मित्वकार्यं यत्किमपि वर्तते अष्टाध्याय्याम् अथवा विहितं वर्तते तद्भाक् तत्कार्यं भजते। धातुपाठे अर्थनिर्देशाभावादाः, नाम धातुपाठे अस्य अर्थनिर्देशः न कृतः। अतः आह किमाह अयमिति मूले अयं ज्ञाने ज्ञापने च वर्तते। एवं खलु कथयति प्रच्छज्ञीप्सायाम् इत्यत्र ज्ञाने श्लाघहनुस्थाशपां ज्ञीप्स्यमानः इत्यत्र च ज्ञापने च प्रयोगदर्शनादिति भावः। प्रच्छज्ञीप्सा तज्ञीप्सा इति ज्ञपधातुरेव भवति। एवं खलु श्लाघहनुस्थाशपां ज्ञीप्स्यमानः इति सूत्रं कारके पठितं, तत्र ज्ञापनार्थः वर्तते। अतः सूत्रकारस्य नाम आचार्यस्य व्यवहारेणैव अस्य धातोः अर्थः ज्ञायते इति। ज्ञाने ज्ञापने च। अस्तु, किमर्थं मित्वम् अस्य विहितं, तस्य किं फलं? यद्यपि मित्वचर्चा अस्माभिः गतप्रकरणेषु तत्र तत्र कृता, परन्तु प्रकृते मित्वप्रयोजनम् अपि अस्माभिः अवलोक्यमानं वर्तते। तत्र सूत्रमस्ति अग्रे मितां ह्रस्वः। मितामिति षष्ठ्यन्तं भवति, ह्रस्वः इति प्रथमान्तं भवति। व्याख्याता कथयति ऊदुपधाया गोहः इत्यतः उपधायाः इति दोषोणौ इत्यतः णौ इति चानुवर्तते। तदाह मितामुपधाया इत्यादिना मूले द्रष्टव्यं। मिताम् उपधायाः ह्रस्वः स्यात् णौ परे इति। एवं खलु इति भावः। तर्हि ज्ञप णिच् उपधः वृद्धिः भवति। तदेव व्याख्याता कथयन् अस्ति ज्ञपयतीति। णिचि उपधः वृद्धौ ह्रस्व इति भावः। नाम उपधः वृद्धिः अत उपधायाः इत्यनेन भवति, परन्तु मितां ह्रस्वः इत्यनेन ह्रस्वः भवति। एवञ्च ये ये धातवः अस्माभिः मितः अवलोकयिष्यन्ते तत्र मितां ह्रस्वः इति विधानं स्मर्तव्यम्। अतः प्रकृते ज्ञापयति इति रूपं न भविष्यति, ह्रस्वपूर्वकतया ज्ञपयति इत्यादीनि रूपाणि भविष्यन्ति। अस्य रूपाणि वदामः।
तत्र लटि परस्मैपदपक्षे ज्ञपयति ज्ञपयतः ज्ञपयन्ति ज्ञपयसि ज्ञपयथः ज्ञपयथ ज्ञपयामि ज्ञपयावः ज्ञपयामः। आत्मनेपदपक्षे ज्ञपयते ज्ञपयते ज्ञपयेते ज्ञपयन्ते ज्ञपयसे ज्ञपयेथे ज्ञपयध्वे ज्ञपये ज्ञपयावहे ज्ञपयामहे। लिटि ज्ञपयाञ्चकार ज्ञपयाञ्चक्रतुः ज्ञपयाञ्चक्रुः ज्ञपयाञ्चकर्थ ज्ञपयाञ्चक्रतुः ज्ञपयाञ्चक्र ज्ञपयाञ्चकार ज्ञपयाञ्चकर ज्ञपयाञ्चक्रुव ज्ञपयाञ्चक्रुम। भुवः अनुप्रयोगे ज्ञपयां बभूव ज्ञपयां बभूवतुः ज्ञपयां बभूवुः ज्ञपयां बभूविथ ज्ञपयां बभूवथुः ज्ञपयां बभूव ज्ञपयां बभूव ज्ञपयां बभूविव ज्ञपयां बभूविम। असः अनुप्रयोगे ज्ञपयामास ज्ञपयामासतुः ज्ञपयामासुः ज्ञपयामासिथ ज्ञपयामासथुः ज्ञपयामास ज्ञपयामास ज्ञपयामासिव ज्ञपयामासिम। आत्मनेपदपक्षे ज्ञपयाञ्चक्रे ज्ञपयाञ्चक्राते ज्ञपयाञ्चक्रिरे ज्ञपयाञ्चकृषे ज्ञपयाञ्चक्राथे ज्ञपयाञ्चकृड्ढे ज्ञपयाञ्चक्रे ज्ञपयाञ्चक्रुवहे ज्ञपयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे ज्ञपयिता ज्ञपयितारो ज्ञपयितारः ज्ञपयितासि ज्ञपयितास्थः ज्ञपयितास्था ज्ञपयितास्मि ज्ञपयितास्वः ज्ञपयितास्मः। आत्मनेपदपक्षे ज्ञपयिता ज्ञपयितारो ज्ञपयितारः ज्ञपयितासे ज्ञपयितासाथे ज्ञपयिताध्वे ज्ञपयिताहे ज्ञपयितास्वहे ज्ञपयितास्महे। लृटि परस्मैपदपक्षे ज्ञपयिष्यति ज्ञपयिष्यतः ज्ञपयिष्यन्ति ज्ञपयिष्यसि ज्ञपयिष्यथः ज्ञपयिष्यथ ज्ञपयिष्यामि ज्ञपयिष्यावः ज्ञपयिष्यामः। आत्मनेपदपक्षे ज्ञपयिष्यते ज्ञपयिष्येते ज्ञपयिष्यन्ते ज्ञपयिष्यसे ज्ञपयिष्येथे ज्ञपयिष्यध्वे ज्ञपयिष्ये ज्ञपयिष्यावहे ज्ञपयिष्यामहे। लोटि परस्मैपदपक्षे ज्ञपयतु ज्ञपयतात् ज्ञपयतां ज्ञपयन्तु ज्ञपय ज्ञपयतात् ज्ञपयत्तं ज्ञपयत ज्ञपयानि ज्ञपयाव ज्ञपयाम। आत्मनेपदपक्षे ज्ञपयतां ज्ञपयेतां ज्ञपयन्तां ज्ञपयस्व ज्ञपयेथां ज्ञपयध्वं ज्ञपयै ज्ञपयावहै ज्ञपयामहै। लङि परस्मैपदपक्षे अज्ञपयत् अज्ञपयताम् अज्ञपयन् अज्ञपयः अज्ञपयतम् अज्ञपयत अज्ञपयम् अज्ञपयाव अज्ञपयाम। आत्मनेपदपक्षे अज्ञपयत अज्ञपयेताम् अज्ञपयन्त अज्ञपयः अज्ञपयेथाम् अज्ञपयध्वम् अज्ञपये अज्ञपयावहि अज्ञपयामहि। विधिलिङ्गि परस्मैपदपक्षे ज्ञपयेत् ज्ञपयेतां ज्ञपयेयुः ज्ञपयेः ज्ञपयेतं ज्ञपयेत ज्ञपयेयं ज्ञपयेव ज्ञपयेम। आत्मनेपदपक्षे ज्ञपयेत् ज्ञपयेत ज्ञपयेयातां ज्ञपयेरन् ज्ञपयेथाः ज्ञपयेयाथां ज्ञपयेध्वं ज्ञपयेय ज्ञपयेवहि ज्ञपयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे ज्ञप्यात् ज्ञप्यास्तां ज्ञप्यासुः ज्ञप्याः ज्ञप्यास्तं ज्ञप्यास्ता ज्ञप्यासं ज्ञप्यास्व ज्ञप्यास्म। आत्मनेपदपक्षे ज्ञपयिषीष्ट ज्ञपयिषीयास्तां ज्ञपयिषीरन् ज्ञपयिषीष्ठाः ज्ञपयिषीयास्थां ज्ञपयिषीढ्वं ज्ञपयिषीय ज्ञपयिषीवहि ज्ञपयिषीमहि। ततः लुङि परस्मैपदपक्षे अजिज्ञपत् अजिज्ञपताम् अजिज्ञपन् अजिज्ञपत् अजिज्ञपत् अजिज्ञपताम् अजिज्ञपन् अजिज्ञपः अजिज्ञपतम् अजिज्ञपत अजिज्ञपम् अजिज्ञपाव अजिज्ञपाम। आत्मनेपदपक्षे अजिज्ञपताम् अजिज्ञपेताम् अजिज्ञपन्ताम् नैव। आत्मनेपदपक्षे अजिज्ञपत अजिजपेताम् अजिज्ञपन्त। मध्यमपुरुषे अजिज्ञपथाः अजिज्ञपेथाम् अजिज्ञपध्वम्
अजी ज्ञपे अजी ज्ञपावहि अजी जपामहि। लृङि परस्मैपदपक्षे अज्ञपयिष्यत् अज्ञपयिष्यत् अज्ञपयिष्यताम् अज्ञपयिष्यन् अज्ञपयिष्यः अज्ञपयिष्यतम् अज्ञपयिष्यत अज्ञपयिष्यम् अज्ञपयिष्याव अज्ञपयिष्याम। आत्मनेपदपक्षे अज्ञपयिष्यत अज्ञपयिष्येताम् अज्ञपयिष्यन्त अज्ञपयिष्यथाः अज्ञपयिष्येथाम् अज्ञपयिष्यध्वम् अज्ञपयिष्ये अज्ञपयिष्यावहि अज्ञपयिष्यामहि इति ज्ञपधातोः रूपाणि भवन्ति। अग्रे यम च परिवेषणे व्याख्याता कथयति चान्मिदिति यमपरिवेषणे चान्मिदिति मूले उक्तं खलु चान्मित् नाम इति अनुकृष्यते इति शेषः। नाम गतधातौ मित्त्वं यद्विहितं तस्य अत्र अनुवर्तनं भवति इति भावः। कथयति अग्रे यमधातुः परिवेषणे णिचन् लभते मित्कार्यभाक् च इत्यर्थः। मित्संज्ञकः इति वा नाम मित्संज्ञकः भवति इति वा अत्र अवगन्तव्यम् इति भावः। एवं खलु। तत्र परिवेषणम् अत्र नाम कस्मिंश्चित् परिधौ बन्धनं, न तु कस्मैचित् भोजनदानम् इत्यपि अत्र अग्रे उच्यमानम् अस्ति। परिवेषणम् इह वेष्टनम् एवं खलु वा न वा? न तु भोजना नापि वेष्टन इति व्याख्याता कथयति वेष्टनमिति मूले उक्तं खलु परिवेषणमिह वेष्टनं कथयति परिवेशस्तु परिधिः इति कोशादिति भावः। तदेव परिधेः बन्धनविशेषार्थः अत्र भवति। न तु भोजनमिति कथयति भुजेः हेतुमण्यन्तात् स्त्रियाम् इत्यधिकारे ण्याससन्धौ युच् क्लीबत्वं लोकात्। एवं खलु। नाम भोजनम् इति वस्तुतः नपुंसकलिङ्गे यद् प्रयुज्यते तद् लोकात् नाम लोके तद्भवति। वस्तुतः भोजना कथयति भोजना इत्येव क्वचित् पाठः मूले भोजना इति खलु दृश्यते। भोक्तुः पात्रे भोज्यद्रव्योपकल्पनम् इह न परिवेषणम् इत्यर्थः। भोजनायां यमेः हेतुमण्यन्तस्य अमन्तत्वादेव मित्त्वसिद्धेरिति भावः। एवं खलु। अमन्तानां मित्त्वं भवति। तद्विषये अग्रे पठिष्यते आगमिष्यति विचारः। अतः प्रकृते भोजनार्थे अयं धातुः नास्ति इति अत्र उच्यते। परिवेष्टते इत्यर्थः। एवं खलु। तत्र यमयति चन्द्रं परिवेष्टते इत्यर्थः इत्युक्तं खलु। कथयति अनेन इह परिविशेः नाम परिविशि इति धातुः यः परिविशेः ण्यन्ताल्युटि परिवेषणशब्दः इति सूचितं। न च वेष्टने अपि अर्थे यमेः अमन्तत्वादेव सिद्धे मित्त्वविधिर्व्यर्थ इति वाच्यं। न कम्यमि चमाम् इति मित्त्वप्रतिषेधप्रकरणस्थे यमः अपरिवेषणे इति घटाद्यन्तरगणसूत्रे अपरिवेषणे इति पर्युदासात् भोजनतः अन्यत्र वेष्टने अर्थे मित्त्वनिषेधस्य प्राप्तौ मित्त्वप्रापणार्थत्वात् यमो अपरिवेषणे इत्यत्र परिवेषणशब्देन भोजनायाः एव विवक्षितत्वेन वेष्टने यमेः मित्त्वनिषेधस्य प्रसङ्गात्।
अत एव यमिः भोजनातः अन्यत्र न मिदिति व्याख्यातं मूलकृता इति। मूले भोजनायां तु यमोपरिवेशणे इति मित्त्वनिषेधविधौ भोजनायाः पर्युदासादेव तत्र मित्त्वनिषेधाभावात् अमन्तत्वादेव मित्त्वप्राप्तेः इह चुरादौ परिवेषणशब्देन वेष्टनमेव विवक्षितं न तु भोजना इत्यास्तां तावत् इति विशिष्टः कश्चन विचारः अत्र विहितः। अस्तु, अत्र एतं विचारं पुनः एकवारं संस्मृत्य अग्रे गमिष्यामः। अग्रिमे पाठे अद्यतनपाठः तावदत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे त्रयोदशः एष पाठः सम्पन्नतां गतः। तत्र यम इत्यस्य अस्य धातोः यम इत्यस्य धातोः रूपाणि वयम् अग्रिमे पाठे वदिष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।